श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरि ओम। श्रीश्च ते लक्ष्मीश्च पत्न्यावहु रात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याक्तम् इष्णन्निखाणामुम् इखाण सर्वलोकम् इखाण अक्षस्रः परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसेञ्च जर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददतीं हस्तैः प्रसन्नाननां सेवे सैरिवमर्दिनीमिह महां लक्ष्मीं सरोजस्थितां गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि कुलायिने घृतवती पुरन्धिः स्यूने सीदसदने पृथिव्याः अभिद्वारुद्रापसभूग्रेडन्त्रिमा ब्रह्मभिः सौ भगायाश्विनाध्वर्युषा दयदामि हत्वा हरिद्रादिसकलसौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि ऋतुकालोद्भव पुष्पाणि समर्पयामि सुमाल्यानि सुगन्धीनि मालत्यादीनि वै प्रभो मया नीतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम् ऋतुकालोद्भव पुष्पाणि समर्पयामि सायंकाले नैवेद्यः अन्नपतेन्नस्य नूदे जनमेवस्य शुग्मेनाः प्रप्रदातारन्तारिख उरजन्नूदे हृद्विपदे चतुःपदे। Om Sai Ram. Thanks for watching. Please support and subscribe to my channel Sai Shraddha and Saburi.